Hi, my name is Shailaja. My first visit to the Rameshwaram 2 temple was very divine experience to me. As soon as I entered to the temple, I sensed like it's very calm and positive energy feel. I'm blessed to perform Abhishekam to the Shivalingam for first time. While doing the Abhishekam, I felt like it's direct connection with the devotional connection with the Lord Shiva. So I'm very blessed to perform this Abhishekam. The temple was really very nice and calm. ఇక్కడికి రావడం చాలా బాగా అనిపించింది. రాధిక ఎక్కడ గుడిలో మనం అలా గర్భగుడిలోకి వెళ్ళి మనతో అభిషేకం అలా చేయించారు కదా, ఇక్కడ రావడం వల్ల అవకాశం దొరికింది అందరికి. అందరం చాలా హ్యాపీగా మహా నైవేద్యం పెట్టి మనస్ఫూర్తిగా 365 ఒత్తులు కూడా వెలిగించుకుని వెళ్ళాం ఇక్కడి నుంచి. I feel very good. I felt very nice, and I felt like inside Shiva is something is doing for me. So when I'm doing this puja, goosebumps are coming for me. And I felt first time I did this Abhishekam and all, so it's very nice. वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक्ष मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्तीनि च मे परोगुंसि च मे शरीराणि च म आयुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्यैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे यज्ञेन कल्पन्ताम्
शं च मे मयस्य मे प्रियं च मे नो कामस्य मे सौमनसश्च मे भगस्य मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् ऊर्च मे सूनृतां च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मा औद्भिद्यं च मे यज्ञेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मेनं च मे क्षुच्च मे यज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मरुद्धं च मारुद्धिश्च मे क्लृप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे यज्ञेन कल्पन्ताम् अग्निश्च मा आपश्च मे वीरुदश्च मा ओषधयश्च मे कृष्टपत्स्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे तश्च मा येमश्च मा इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मा इन्द्रश्च मे सोमश्च मा इन्द्रश्च मे सविता च मा इन्द्रश्च मे सरस्वती च मा इन्द्रश्च मे पूषा च मा इन्द्रश्च मे बृहस्पतिश्च मा इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च मा इन्द्रश्च मे वरुणश्च मा इन्द्रश्च मे धाता च मा इन्द्रश्च मे त्वष्टा च मा इन्द्रश्च मे मरुतश्च मा इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम्